श्रीमद् वाल्मीकि रामायणं बालकाण्डं एकसप्ततितमः सर्गः। जनकः स्ववंशं प्रस्तुत्य रामलक्ष्मणाभ्यां सीतोर्मिलयोर्दानं प्रतिजज्ञे। एवं ब्रुवाणं जनकः प्रत्युवाच कृताञ्जलिः, श्रोतुमर्हसि भद्रन्ते कुलं न परिकीर्तितं, प्रदाने हि मुनिश्रेष्ठ कुलं निरवशेषतः, वक्तव्यं कुलजातेन तन्निबोध महामते, राजा भूत्रिषु लोकेषु विश्रुतस्वेन कर्मणा, निमि परमधर्मात्मा सर्वसत्त्ववताम्बरः, तस्य पुत्रो मिथिर्नाम जनको मिति पुत्रकः, प्रथमो जनको राजा जनकादद्युवा अद्युतावसुः, उदावसोऽस्तु धर्मात्मा जातो वै नन्दिवर्धनः, नन्दिवर्धसुतशूरः सुकेतुर्नाम नामतः, सुकेतोरपि धर्मात्मा देवरातो महाबलः, देवरातस्य राजे राजर्षे बृहत्रत इति स्मृतः, बृहत्रतस्य शूरो भून् महावीरः प्रतापवान्, महावीरस्य धृतिमान् सुधृति सत्यविक्रमः, सुधृतेरपि धर्मात्मा दृष्टकेतुः सुधार्मिकः, दृष्टकेतोश्च राजर्षे हर्यश्च इति विश्रुतः, हर्यश्वस्य मरुः पुत्रो मरोः पुत्र प्रतीन्दकः, प्रतीन्दकस्य धर्मात्मा राजा कीर्तिरतस्सुतः, पुत्रकीर्तिरतस्यापि देवमीढ इति स्मृतः, देवमीढस्य विबुधो विबुधस्य महीद्रकः, महीद्रकसुतो राजा कीर्तिरातो महाबलः, कीर्तिरातस्य राजर्षे महारोमाव्यजायत, महारोम्नस्तु धर्मात्मा स्वर्णरोमाव्यजायत, स्वर्णरोम्नस्तु राजर्षे ह्रस्वरोमाव्यजायत, तस्य पुत्रद्वयं राज्ञो धर्मज्ञस्य महात्मनः, ज्येष्ठोऽहमनुजो भ्राता मम वीरः कुशध्वजः, मां तु ज्येष्ठं पिता राजे सीभिषिच्य पिता मम, कुशध्वजं समावेश्य भारं मैवनङ्गतः, वृद्धे पितरि स्वर्याते धर्मेण दुरमावहम्, भ्रातरं देव सङ्काशं स्नेहात् पश्यन् कुशध्वजं, कस्याचित् त्वत्कालस्य साङ्कश्यादागतः पुरा, आगतः पुरात् सुधन्वा वीर्यवान् राजा मिथिलामवरोधकः, स च मे प्रेषयामास शैवं धनुरनुत्तमं, सीता च कन्या पद्माक्षी मह्यं वै दीयतामिति, तस्या प्रदानान् महर्षे युद्धमासीन्मया सह, सहतो विमुखो राजा सुधन्वा तु मया रणे, निहत्यतं मुनिश्रेष्ठ सुधन्वानं नराधिपं, साङ्काशे भ्रातरं शूरम् अभ्यषिञ्चं कुशध्वजं, कनीयानेश मे भ्राताहं ज्येष्ठो महामुने, ददामि परमप्रीतो वध्वौ ते मुनिपुङ्गव, सीतां रामाय भद्रन्ते ऊर्मिलां लक्ष्मणाय वै, वीर्यशुल्कां मम सुतां सीतां सुरसुतोपमां, द्वितीयां ऊर्मिलां चैव त्रिर्वदामि न संशयः, ददामि परमप्रीतो वध्वौ ते मुनिपुङ्गव, रामलक्ष्मणयो राजन् गोदानं कारयस्वः, पितृकार्यं च भद्रन्ते ततो वैवाहिकं कुरु, मघाह्यद ह्यद्य महाबाहो तृतीया दिवसे प्रभो, फल्गुन्यामुत्तरे राजन् तस्मिन् वैवाहिकं कुरु, रामलक्ष्मणयोरर्थे दानं कार्यं सुकोदयम्। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकसप्ततितमः सर्गः।